वंदे वेदान्तकर्पूरवासितस्वान्तमन्वहं वातूलकुलजीवातुं श्रीनिवासमहागुरुं। रम्योपयन्तृमुनिवर्य दयानिवासं रामानुजं यतिपतिं करुणामृताब्धिं वन्दे मनोज्ञवरदाह्वयम् आत्मवन्तम् आजन्मसिद्धपरिपूत चरित्रबोधम् रम्योपयन्तृमुनिवर्य दयानुभाव संसिद्धसद्गुणगणौघ महार्णवाय रामानुजाय मुनये यमिनां वराय नाथाय मामककुलस्य नमोस्तु नित्यम्। श्रीरम्यजामातृमुनीन्द्रपादकञ्जातभृङ्गं करुणान्तरङ्गं रामानुजं नौमि मुनिं मदीय हृच्चन्द्रकान्तोपलपूर्णचन्द्रम् वन्दे वात्सल्यसौशील्यज्ञानादिगुणसागरं रामानुजमुनिं रम्यजामातृमुनिजीवितम्। वन्दे वानमहाशैल रामानुजमहामुनिं यदनादरसव्रीडं अन्तरालाश्रमद्वयम् रम्यजामातृयोगीन्द्र प्रसाद प्रथमास्पदं रामानुजमुनिं वन्दे
कामादि दुरितापहम् रामानुज मुनिं वन्दे रमणीय गुणाकरं रागद्वेष विनिर्मुक्तं राजीवदललोचनम् पत्तिं पवनात्मजे लभत या वैराग्यसंपत्पुरा शान्ते शान्तनवे निरन्तरमगाद्वृद्धिं समृद्धां ततः सेयं सम्प्रति यं समेत्य भुवने विद्योततेनैकधा तं रामानुजयोगिनं गुरुवरं पश्येम शश्वद्वयम् यस्य विदग्ध सूरिपरिषच्चित्तापहारक्षमा यद्दैनन्दिनसत्क्रिया यतिवराद्याचारसन्मातृकाः तं रामानुजयोगिवर्य ममलम् ज्ञानादिपूर्णाश्रयं वन्दे सौम्यवरेशयोगि चरणद्वन्द्वारविन्दाश्रयम् यद्गोष्ठी सविधस्थिताः शकुनास्तत्त्वं परं शाश्वतं ज्योतिर्वेदरहस्यसारपठितं नारायण श्रीपतिः किञ्चान्ये चतुराननादिविबुधास्तच्छेषभूता इति व्याकुर्वन्ति परस्परं यतिवरं रामानुजं तं भजे यत्कारुण्यसुधातरङ्गविलसन्नेत्राञ्चलप्रेक्षिताः ये केचित् इमे अर्थपञ्चकविदां मुख्यास्तु सङ्ख्यावतां श्रीमद्व्योममहाचलस्य महितैः कैङ्कर्यजातैर्ध्रुवैः भूयानाश्रितकल्पको विजयते रामानुजोऽयं मुनिः Thank you.
अस्थिस्नायुवसाश्रमांस निचिते अनित्ये विकरास्पदे देहे अस्मिन्ननहं यहं मतिकरे शब्दादिसेवा परे श्रीमद्वैष्णवमत्परार्य विमुखे मय्यप्यकाशिदया यस्तं व्योममहागिरेः परिपणं रामानुजं तं भजे विद्याकेलिगृहं विरक्तिलतिका विश्रान्तिकल्पद्रुमम् प्रोन्मीलद्गुणदिव्यरत्नपटलि निक्षेपमञ्जूषिकाम् श्रीमल्लक्ष्मणयोगिवर्यपदवी रक्षैक दीक्षा गुरुं श्रीमद्व्योममहाचले च निरतं रामानुजार्यं श्रये कान्तोपयन्तृमुनिवर्यदयानिवासम् वैराग्यमुख्यमहनीयगुणाम्बुराशिं श्रीदेवनायकपदप्रणयप्रवीणम् रामानुजं यतिपतिं प्रणमामि नित्यम्।